ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं प्रसूनवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तास्तुतममरगणैर्व्याघ्रकीर्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ॐ नमः शिवाय। ध्यानं ध्यानार्थे बिल्वपत्रं समर्पयामि। लु भगवान्लाई चढाइदिनुहोस् त शङ्करजीलाई। पूजा गर्दा बोल्नु हुँदैन है। अब पाद्य जल चढाउनुहोस्। ॐ नमस्ते रुद्रमन्य भवतो तैकवे नमः बाहोभ्यामतते नमः। पादयो पाद्यजलं समर्पयामि। साम सदाशिवाय नमः। हस्ते अर्घ्यं समर्पयामि। मुखे आचमनीं समर्पयामि। पुनराचमनीं समर्पयामि। पञ्चामृतं समर्पयामि। शुद्धोदकं समर्पयामि। वस्त्रं वस्त्रं यज्ञोपवीतं समर्पयामि। गन्धं विलेपयामि। गन्धं विलेपयामि। श्रीखण्डं चन्दनं दिव्यं गन्धाद्यं समारोहणं विलेपनं सुराश्रेष्ठ चन्दनं प्रतिगृहीतं गन्धं विलेपयामि। अक्षतान् अक्षन्नमिव दन्त यवप्रियादुखद हस्तोखद शोभानुप्राणभिष्टयमति नानाविधानि पुष्पाणि बीजं कपर्दिनि विशल्यबाणवा उतने शनिश्चैखव आभुरस्य निखङ्गदेः माला माल्यादीनि सुगन्धीनि माल्यत्यादीनि वै प्रभो मया नीतानि पुष्पाणि पूजार्थं प्रतिगृह्यतां। पुष्पमालां च समर्पयामि। साम सदाशिवाय नमः। त्यो माथिको जलधारा चाहिँ अहिले निकालिदिनु। पुष्पमालां धूपं दीपं धूपबाती गरौँ। ॐ धूरासि दुर्वधुर्वन्तं दुर्वतं ज्योष्मान् दुर्वतितं दुर्वजं वयं दुर्वामहं देवानामशिवनितमगुं शशितमं पपृतमं जुष्टतमं देवभूतमं वनस्पतिरसद्भूतो गन्धाढ्यो गन्ध उत्तम आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां। धूपमाग्रपयामि दीपं दर्शयामि। साम सदाशिवाय नमः। धूपदीपान्ते हस्तप्रक्षालयेत् नैवेद्यं च निवेदयेत्। नैवेद्य यसो स्पर्श गराएर बाहिर राख्नु है, त्यो भित्र बिग्रिन्छ। ॐ अन्नं चतुर्विधं युक्तं रसैषदि समन्वितं भक्ष्यं भोजनं सहितं नैवेद्यं प्रतिगृह्यतां। नैवेद्यं निवेदयामि। नैवेद्यं चाहिँ आचमनीयं राख्नुहोस्, आचमन गराइदिनुहोस्। तेस्रो बटुकाको पानी 5 पटक प्राणाय स्वाहा, अपनाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। नैवेद्यं चाहिँ आचमनीयं समर्पयामि। मुखवासाते ताम्बूलं पूगीफलम्। अब एउटा सुपारी पूगीफलं महत् दिव्यं नागपल्लितलिरतम् एलाचूर्णादि संयुक्तं ताम्बूलं प्रतिगृह्यतां। द्रव्यदक्षिणा हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पत्रिकाशिर सदाधार पृथ्वीन्द्या मुतिवां कस्मै देव अविका विधेम। द्रव्यदक्षिणां च समर्पयामि। साम सदाशिवाय नमः। अब हातमा पुष्प लिएर प्रार्थना गरौँ। बेलपत्र पुष्प लिएर। बेलपत्र पुष्प, सेता पुष्प, पहेँला पुष्प लिएर प्रार्थना गरौँ। ठिक छ, अघि चढाइयो भएको। ॐ ध्याये नित्यं ॐ नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। मन्दाकिनी शैलचन्दन चर्चिताय नन्दीश्वर प्रमथनाथ महेश्वराय मन्दार पुष्प पुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरी वजनाब्दवृन्द सूर्याय दक्षाधोरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भव गौतमार्य मुनीन्द्रदेवार्जितशेखराय चन्द्रार्क वैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय। मन्दारमाला कुलितालकायै कपालमालाङ्कितशेखराय दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय। ॐ नमः शिवाय। ध्यानं ध्यानार्थे पुष्पं स समर्पयामि। साम सदा शिवाय नमः। चढाइदिनुहोस्। अब त्यो जलधारा राखेर नि। जलधारा गरिदिउँ।